प्रिय प्रेक्षकाः नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी आगोलमेखला वित्त अनिश्चितत्वे अपि भारतनिर्यातमेखला अचञ्चला एव प्रचलति। भारतराष्ट्रनिर्यातमेखलायां पुरोगतिः एव दृश्यते। सेप्टेम्बर् मासे भारतस्य आयातमेखला 7.47% वर्धना रेखाङ्किता। आयश्च 38,600 कोटि रूप्यकाणि संवर्धिताः सन्ति। अमेरिका राष्ट्रपतेः श्री डोनाल्ड ट्रम्प महोदयस्य भारतं प्रति 50% वाणिज्यकरस्य पश्चात्तले अमेरिका राष्ट्रं विरुद्ध्य नूतन राष्ट्रविपण्यां प्रवेश्य एव वित्ताभिवृद्धिः सञ्जाता अस्ति। आयातमेखलायां च सुवर्णस्य क्रूड ऑयल तैलस्य आयातानि वर्धितानि सन्ति। केरळसर्वकारस्य प्रथम अवयवपरिवर्तन आतुरालयः कोळिकोड समाजे चेवायूर त्वग्रोग आतुरालये आरब्धुं प्राथमिकपद्धति रेखा स्वास्थ्यसङ्घाय समर्पितवान्। 43,600.88 कोटि रूप्यकाणि व्ययीकृत्य एव पद्धतेः आरम्भः। एतदर्थं धनसमाहरणं किफ्बी सङ्घात् सम्पादयितुं च निश्चिताय। चेवायूर त्वग्रोग आतुरालयस्य 20 एकर् भूमिः 30 वर्षेषु भाडिकाव्यवस्थायां स्वीकृत्य एव पद्धतिः प्रारभते। 3 घट्टेषु एव पद्धत्याः पूर्तीकरणं भविष्यति। 6 अट्टायुक्तेषु 4 प्रासादेषु एव आतुरालयः अवयवदानसम्बन्धि सर्वप्रवर्तनानि एकछत्रान्तरे स्थापितुमेव पद्धतिः। आतुरालयं विना गवेषणम् अध्यापनं परिशीलनं च पद्धत्याम् आविर्भवन्ति। धन्यवादः।